फलिन्यो न ओषधयो फलिन्यो न ओषधयः न ओषधयो न ओषधयः पच्यन्तमोषधयो न ओषधयः ओषधयः पच्यन्तमोषधयः पच्यन्त योगक्षेमः पच्यन्तमोषधयः पच्यन्त योगक्षेमः पच्यन्त योगक्षेमः पच्यन्त योगक्षेमो नो योगक्षेमः पच्यन्त योगक्षेमो नः योगक्षेमो नो योगक्षेमो नः कल्पदा नो योगक्षेमो नः कल्पदा फलिन्यो न ओषधयो फलिन्यो न ओषधयः न ओषधयो न ओषधयः पच्यन्तमोषधयो न ओषधयः पच्यन्त ओषधयः पच्यन्तमोषधयः पच्यन्त योगक्षेमः पच्यन्त